ॐ श्रीगुरुभ्यो नमः। ॐ अथात्मानं शिवात्मानं श्रीरुद्ररूपं ध्यायेत्। शुद्धस्फटिकसङ्काशं त्रिनेत्रं पञ्चवक्त्रकं गङ्गाधरं दशभुजं सर्वाभरणभूषितं नीलग्रीवं शशाङ्काङ्गं नागयज्ञोपवीदिनं व्याघ्रचर्मोत्तरीयञ्च वरेण्यमभयप्रदं कमण्डलुवक्षसूत्रे च दधानं शूलपाणिनं ज्वलन्तं पिङ्गलजडं शिखामध्योदधारिणं वृषस्कन्दसमारूढम् उमादेहार्धधारिणम् अमृतेनाप्लुतं हृष्टं दिव्यभोगसमन्वितं दिग्देवतासमायुक्तं सुरासुरनमस्कृतं नित्यं च शाश्वतं शुद्धं ध्रुवमक्षरमव्ययं सर्वं व्यापिनमीशानं रुद्रं वै विश्वरूपिणम् उमामहेश्वराभ्यां नमः। प्रजनने ब्रह्मातिष्ठतो पादयोर्विष्णुस्तिष्ठतो हस्तयोर्हरतिष्ठतो वाक्योरिन्द्रस्तिष्ठतो झठरे अग्निस्तिष्ठतो हृदये शिवस्तिष्ठतो खण्डे वसवस्तिष्ठन्तो वक्त्रे सरस्वती तिष्ठतो नासिकयोर्वायुतिष्ठतो नयनयो चन्द्रादित्यो तिष्ठेतां कर्णयो अश्विनो तिष्ठेतां ललाटे रुद्रास्तिष्ठन्तो मूर्धन्यादित्यास्तिष्ठन्तो शिरसि महादेवस्तिष्ठतो शिखायां वामदेवस्तिष्ठतो पृष्ठे पिनाकी तिष्ठतो पुरतः शूली तिष्ठतो पार्श्वयो शिवाशङ्करो तिष्ठेतां सर्वतो वायुस्तिष्ठतो ततो बहिः सर्वतोऽग्निर्ज्वालामाला परिवृततिष्ठतो सर्वे शङ्खेषु सर्वा देवताः यथास्थानं तिष्ठन्तो मां रक्षन्तो सर्वान् महाजनान् रक्षन्तो अग्निर्मे वाचिस्थितः वाक्हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणे वायुर्मे प्राणे स्थितः प्राणो हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणे सूर्यो मे चक्षुषि स्थितः चक्षुर्हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणे चन्द्रमा मे मनसि स्थितः मनो हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणे दिशो मे श्रोत्रे स्थिताः श्रोत्रगं हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणे आपो मे रेतसि स्थिताः रेतो हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणे पृथिवी मे शरीरे स्थिता शरीरगं हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणे ओषधिवनस्पतयो मे लोमसु स्थिताः लोमानि हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणे इन्द्रो मे बले स्थितः बलगं हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणे पर्जन्यो मे मूर्धनि स्थितः मूर्धा हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणे ईशानो मे मन्यो स्थितः मन्युर्हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणे आत्मा म आत्मनि स्थितः आत्मा हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणे पुनर्म आत्मा पुनरायुरागाद पुनः प्राणः पुनरागोतमागाद वैश्वानरो रश्मिभिर्वावृतानः अन्तत्तिष्ठत्वमृतस्य कोपाः आराधितो मनुष्येस्तं सिद्धेर्देवासुरादिभिः आराधयामि भक्त्या त्वामनुग्रहाण महेश्वरा आयुराशात्ते सुप्रजास्त्वमाशात्ते सजातवनस्यामाशात्ते उत्तरान् देवयज्ञामाशात्ते भूयो हविष्करणमाशात्ते दिव्यन्दामाशात्ते विश्वं प्रियमाशात्ते
यतनेन हविषाशाते ततः स्यात् तदध्यात् ततस्मै देवारासन्दां ध्याये निरामयं वस्तु सर्गस्थितिलयादिकं निर्गुणं निष्कलं नित्यं मनोवाचामकोचरं गङ्गाधरं शशिधरं जटामुकुटशोभितं श्वेतबोधित्रपुण्ड्रेण विराजितललाटकं लोचनत्रयसम्पन्नं स्वर्णकुण्डलशोभितं स्मेराननं चतुर्बाहुं मुक्ताहारोपशोभिताम् अक्षमालां सुधाकुम्भं चिन्मयीं मुद्रिकामपि पुस्तकञ्जभुजैर्दिव्ये दधानं पार्वतीं पदिं श्वेताम्बरधरं श्वेतं रत्नसिंहासनस्थितं सर्वाभीष्टप्रदातारं वडमूलनिवासिनं वामाङ्गे संस्थितां गौरीं बालार्कायुधसन्निभां जपाकुसुमसाहस्र समानश्रियमीश्वरीं सुवर्णरत्नखचित मकुटेन विराजितां ललाटभट्टसम्राजद संलग्नतिलकाञ्चितां राजीवायतनेत्रां नीलोत्पलदलेक्षणां सन्तप्तहेमरजित ताढङ्गाभरणान्वितां ताम्बूलचर्वणरद रत्नजिह्वाविराजितां पताकाभरणोपेतां मुक्ताहारोपशोभितां स्वर्णकङ्कणसंयुक्तैर्चतुर्बाहुयुधां सुवर्णरत्नखचित काञ्चीदामविराजितां कदलीललितस्तम्भ सन्निपोर्युगान्वितां श्रिया विराजितपदां भक्तत्राणपरायणाम् अन्योन्यासृष्टहृद्बाहु गौरीशङ्करसंज्ञकं सनातनं परं ब्रह्म परमात्मानमव्ययम् आवाहयामि जगदाम् ईश्वरं परमेश्वरं मङ्गलायतनं देवं युवानमतिसुन्दरं ध्यायेत् कल्पतरोन्मूले सुहासीनं सहोमया ॐ अस्य श्री रुद्राध्यायप्रश्नमहामन्त्रस्य अघोरऋषिः अनुष्टुप्छन्दः सङ्कर्षणमूर्तिस्वरूपो योऽसावादित्यः परमपुरुषसयेष मृत्युञ्जय रुद्रो देवता नमः शिवायेति बीजं शिवतरायेति शक्तिः नमः सोमायेति कीलकम् आदित्यात्मकश्रीरुद्रप्रसादसिद्ध्यर्थे जपे विनियोगः अग्निहोत्रात्मने अङ्गुष्ठाभ्यां नमः दर्शपूर्णमासात्मने तर्जनीभ्यां नमः चातुर्मास्यात्मने मध्यमाभ्यां नमः निरूढपशुबन्धात्मने अनामिकाभ्यां नमः ज्योतिष्ठोमात्मने कनिष्ठिकाभ्यां नमः सर्वक्रत्वात्मने करदरकरपृष्ठाभ्यां नमः अग्निहोत्रात्मने हृदयाय नमः दर्शपूर्णमासात्मने शिरसे स्वाहा चातुर्मास्यात्मने शिखायै वषड् निरूढपशुबन्धात्मने कवचाय हुं ज्योतिष्ठोमात्मने नेत्रत्रयाय वौषड् सर्वक्रत्वात्मने अस्त्राय फड् भोद्भवस्वरोधि दिग्बन्धः ध्यानम् आपातालनवस्थान्तभुवनां ब्रह्माण्डमाविस्फुरत् ज्योतिष्पाटिकलिङ्गमौलिविलसत्पूर्णेन्दुवान्तामृतैः अत्तोकापुलमेकमीशमनिशं रुद्रानुवागाञ्जपन् ध्याये दीप्ससिद्धये द्रुतपदं विप्रो विषिञ्चेच्छिवम् पीडं यस्य दरिद्री जलधरकलशं लिङ्गमाकाशमूर्तिं नक्षत्रं पुष्पमाल्यं ग्रहणकुसुमं चन्द्रवन्यकनेत्रं पुष्टिसप्तसमुद्रं भुजगिरिशिखिरं सप्तपातालपादं वेदं वक्त्रं षडङ्गं दशदिशिवदनं दिव्यलिङ्गं नमामि ब्रह्माण्डव्याप्तदेहा बस्समुरजा भासमाना भुजङ्गे कण्ठे काला कपर्धा कलशशिखिला चण्डहोदण्डहस्ताः त्र्यक्ष्या रुद्राक्षमाला प्रकृतिभिभवा शाम्भवा मूर्तिभेदाः रुद्राः श्रीरुद्रसूक्तप्रकृतिभिभवाः न प्रयच्छन्तु सौख्यम् ॐ गणानां त्वा गणपतिगं हवामहे कविं कवीनामुपमस्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पद
आनशृण्वन्नोधिभिः सेदसादनम् ॐ श्रीमहागणपतये नमः ॐ शञ्च मे मयच्च मे प्रियञ्च मे नु कामच्च मे सौमनसच्च मे भद्रञ्च मे स्थेयश्च मे वस्यश्च मे यशश्च मे भगश्च मे द्रविणञ्च मे यन्धाच मे धर्ताच मे क्षेमच्च मे धृतिश्च मे विश्वञ्च मे महच्च मे संविश्य मे ज्ञात्रञ्च मे सोच्च मे प्रसोच्च मे क्षीरञ्च मे लयच्च मृदञ्च मे यक्ष्मञ्च मे नामयच्च मे जीवादुच्च मे दीर्घायुत्वञ्च मे अनमित्रञ्च मे भयञ्च मे सुखञ्च मे शयनञ्च मे सोषाच मे सुदिनं च मे ॐ शान्ति शान्ति शान्तिः ॐ नमो भगवते रुद्राय ॐ नमस्ते रुद्रमन्यपहुतोदयिषवे नमः नमस्ते अस्तु धन्मने बाहुभ्यामुतते नमः या दयिषु शिवतमा शिवं बभूवते तनुः शिवाचरव्या या तपतया नो रुद्रमृडया या ते रुद्रशिवा तनूरघोरापापकाशिनी तया नस्तनुवा छन्दमया गिरिछन्दाभिजागशी यामिषङ्गिरिछन्दहस्ते विपश्यत्तवे शिवाङ्गिरित्रताङ्गुरुमायकं से पुरुषं जगद शिवेन वचसा त्वा गिरिशाच्छावदामदे यदा नः सर्वमिज्जगदयक्ष्मकं सुमना असद अध्यवो ददति भक्ता प्रथमो देव्यो विषग अहीगश्च सर्वाञ्जम्बयन् सर्वाच्चयादु धान्यः असौ यत्ताम्रो अरुण उदबभ्रस्व मङ्गलः ये चेमागं रुद्रा अभितो धिक्षुस्थिता सकस्रशो वैशाखं हेडयीमहे असह्यो वसर्पति नीलग्रीवो विलोहितः उदैनं गोपा अदृशन्नदृशन्नुदहार्यः उदैनं विश्वाभूता च दृष्टो मडयादिनः नमो अस्तु नीलग्रीवाय सहस्राक्षाय मेजुषे अदो ये अस्य सत्त्वानो हन्देभ्यो करन्नमः प्रमुञ्जदन्वनस्तमुभयोरात्म्योर्ज्यां याश्च देहत्तयशवपरादा भगवो भवाम् अवदत्यदनुत्वकं सहस्राष्टशतेषु ते निशीरशल्यानां मुखा शिवो नः सुमना भवाम् विज्जन्दनुकवर्धिनो विशल्यो बाणवागं उदाम् अनेशन्यस्येषव आभुरस्य निषङ्गदेः या देहे धर्मेडुट्टमहस्ते बभूवते तनुः तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुजा नमस्ते अस्त्वायुधायानातदाय धृष्णवे उभाभ्यामुतते नमो बाहुभ्यां तव तन्मने परिदे तन्मनो हेतिरस्मान् प्रणक्तु विश्वतः अदो यगिषितिस्तवारे अस्मन्निदेहितम् नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिगाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय शङ्कराय श्रीमन्महादेवाय नमः नमो हिरण्यवाहवे सेनान्ये दिशाञ्च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः सत्पिञ्जराय तुषीमदेपतीनां पतये नमो नमो बब्लुषाय विव्याधिनेन्नानां पतये नमो नमो हरिकेशायोपवीतिने पुष्टानां पतये नमो नमो भवस्य हेत्यै जगदां पतये नमो नमो रुद्राय तदाविने क्षेत्राणां पतये नमो नमः सूदाय हन्द्याय वनानां पतये नमो नमो रोहिताय स्तपतये वृक्षाणां पतये नमो नमो मन्त्रिणे वाणिजाय कक्षाणां पतये नमो नमो भुवन्दये वारिवस्कृताय औषधीनां पतये नमो नम उच्चैर्घोषाय क्रन्दयते पत्नीनां पतये नमो नमः कृष्णभेदाय तावते सत्त्वनां पतये नमः नमः सहमानाय निव्याधिन आव्याधिनीनां पतये नमो नमः कगुबाय गिणे सेनानां पतये नमो नमो निषङ्गिने श्रुतिमते तस्कराणां पतये नमो नमो वञ्जते परिवञ्जते
तायूनां पतये नमो नमो निचेदवे परिचराय अरण्यानां पतये नमो नमस्सृगाविभ्यो जिगागं सद्भ्यो मुष्णतां पतये नमो नमो सिमद्भ्यो नक्तञ्झरद्भ्यप्रजन्तानां पतये नमो नम उष्णीषिणे गिरिचराय कुलुञ्जानां पतये नमो नम युषमद्भ्यो दन्वाविभ्यश्च वो नम निर्मद्भ्यश्च वो नमो नम आदन्वानेभ्यः प्रतिददानेभ्यश्च वो नमो नम आयच्छभ्यो विसृजभ्यश्च वो नमो नमोऽस्यभ्यो विद्यद्भ्यश्च वो नमो नम आसीनेभ्यश्च यानेभ्यश्च वो नमो नमः स्वपद्भ्यो धाघ्रभ्यश्च वो नमो नमः तिष्ठद्भ्यो धावद्भ्यश्च वो नमो नमः सभापतिभ्यश्च वो नमो नमो अश्वेभ्यो अश्वपतिभ्यश्च वो नमः व्यातिनेभ्यो विविध्यन्तेभ्यश्च वो नमो नमः उगणाभ्यस्तृगं हतेभ्यश्च वो नमो नमो गृत्सेभ्यो गृत्सपतिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो महद्भ्यः क्षुल्लकेभ्यश्च वो नमो नमो रतिभ्यो रथेभ्यश्च वो नमो रथेभ्यो रथपतिभ्यश्च वो नमो नमः सेनानिभ्यश्च वो नमो नमः क्षत्रिभ्यः सङ्ग्रहेतृभ्यश्च वो नमो नमः तक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यो कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमः पुञ्जितेभ्यो निषादेभ्यश्च वो नमो नमः यशकृद्भ्यो धन्वकृद्भ्यश्च वो नमो नमो मृगयुभ्यः शुनिभ्यश्च वो नमो नमः श्वपतिभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः सर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कपर्दिने च व्युक्तकेशाय च नमः सहस्राक्षाय च शतधन्मने च नमो गिरिशाय च विभिष्टाय च नमो मेटुट्टमाय चेषुमते च नमो ह्रस्वाय च वामनाय च नमो बृहदे च वर्षीयसे च नमो वृद्धाय च संवृद्धने च नमो अग्र्याय च प्रथमाय च नमः आचवे च अजिराय च नमः शीघ्र्याय च शीभ्याय च नमः ऊर्ण्याय च वस्वन्याय च नमः स्रोतस्याय च द्वीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च वरजाय च नमो मध्यमाय च अपकल्पाय च नमो च कन्याय च बुध्न्याय च नमः सोभ्याय च प्रतिसर्याय च नमो याम्याय च क्षेम्याय च नमः उर्वर्याय च कल्याय च नमः श्लोक्याय च अवसान्याय च नमो वन्याय च कक्ष्याय च नमः स्रवाय च प्रतिस्रवाय च नमः आशुषेणाय च आशुरदाय च नमः शूराय च अवबिन्दते च नमो वर्मिणे च वरूदिने च नमो मिल्मिने च कवचिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हनन्याय च नमो धिष्णवे च प्रमचाय च नमो धूताय च प्रकिताय च नमो निषङ्गिने चेषु धिमते च नमस्तेक्ष्णे च वे चायुतिने च नमः स्वायुताय च सुधन्मने च नमः श्रुत्याय च पत्याय च नमः काट्याय च नीप्याय च नमः सोऽध्याय च सरस्याय च नमो नाध्याय च वैशन्ताय च नमः कोप्याय च वट्याय च नमो वर्ष्याय च नमो मेघ्याय च विद्युत्याय च नम ईद्र्याय च तप्याय च नमो वात्याय च रेश्म्याय च नमो वास्तव्याय च वास्तुपाय च नमः सोमाय च रुद्राय च नमः ताम्राय च अरुणाय च नमः शङ्काय च पशुपतये च नमो उग्राय च भीमाय च नमो अग्रे वताय च दूरे वताय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः तेऽप्याय च कूल्याय च नमः पार्याय च वार्याय च नमः प्रतरणाय चोत्तरणाय च नमः आतार्याय च लाध्याय च नमः षट्व्याय च भेन्याय च नमः सिकत्याय च प्रवाच्याय च नम हिरण्याय च प्रपत्याय च नमः किगंशिलाय च क्षयनाय च नमः कवर्दिने च बुलत्तये च नमो घोष्ठ्याय च गृह्याय च नमः तल्प्याय च गेह्याय च
नमः काट्याय च गह्वरेष्टाय च नमो हृदय्याय च निवेष्प्याय च नमः पाकं सव्याय च रजस्याय च नमः शुक्याय च हरित्याय च नमो लोप्याय च लप्याय च नमो ओव्याय च सोर्म्याय च नमः पर्ण्याय च पर्णसद्याय च नमो पगुरमाणाय च विघ्नते च नमः किदते च प्रकिदते च नमो भक्तिरिकेभ्यो देवानागं हृदयेभ्यो नमो विच्छेनकेभ्यो नमो विचिन्भक्तेभ्यो नम आनिर्हदेभ्यो नम आमी भक्तेभ्यः द्रापे अन्तसत्पदे दरिद्रन्नीललोकिता येषां पुरुषाणामेषां पशूनां माभेम्मा रोमो येषां किञ्चन ममद या ते रुद्रशिवा तनु शिवा विश्वाहबेडजी शिवा रुद्रस्य बेडजी तया नो मण्डजीवते इमागं रुद्राय तपसे कवर्धिने क्षयद्वीराय प्रबलामहे मतिं यथा न शमसद्युपदे चतुष्पदे विश्वं भुट्टं ग्रामे अस्मिन्ननादुरं मृडानो रुद्रो तनो मयस्कृतिक्षयद्वीराय नमसा विदेमदे यच्चञ्जयोश्च मनुराय जे पिता ततस्यामतमरुद्रप्रणीतो मानो महान्तमुदमानो अर्भगं मानौ छन्दमुदमानौ क्षितम् मानो वदेः पितरं मोदमातरं प्रियामानस्तनुवो रुद्रजीरिषः मानस्तोके तनये मान आयुषिमानो गोषुमानो अश्वेषुजीरिषः वीरान्मानो रुद्रपाविदो वदेर्हविष्मन्दो नमसा विदेमदे आरात्ते घोग्न उदपूरुषग्ने क्षयद्वीराय सुम्नमस्मे देयस्तु रक्षाजनो अधिजदेव ब्रूह्यता जनः शर्म यच्चद्युबर्हा सुहिश्रुतं कर्तसदं युवानं मृगन्न भीमुमुखत्वमुग्रं मृडाचरित्रे रुद्रस्तवानो अन्यन्ते अस्मन्निव बन्धुसेनाः परिणो रुद्रस्य हेतुर्विणक्तपरित्वेषस्य दुर्मधिरगायोः अवस्तिरामकवध्यस्तनिष्ठमेढ्ढस्तोकायतनयाय मृडया मेढुट्टमशिवतमशिवो नः सुमना भवा परमे वृक्षायुधन्निदाय कृत्यं वसान आचरविनागं बिभ्रदागये विगिरितविलोकितनमत्ते यत्तु भगवः यात्ते सकस्रगं हेतयोन्यमस्मन्निव बन्धुताः सहस्राणि सहस्रधा बाहुवोत्तव हेतयः तासामीशानो भगवः पराचीना मुखाकृते सहस्राणि सहस्रचो ये रुद्रा अधिभूम्यां तेषागं सहस्रयोजने वदन्वानि जन्मते अस्मिन्महत्यन्नवे एन्दरिक्षे भवा अति नीलग्रीवा शितिकण्ठा सर्वा अतः क्षमाचराः नीलग्रीवा शितिकण्ठादिपकं रुद्रा उपस्थिताः ये वृत्तेषु सत्पिञ्जरा नीलग्रीवा विलोकिताः ये भूतानामतिपतयो विशिखासक्कपर्दिनः ये अन्येषु विध्यन्ति पात्रेर्विपतो जनान् ये पथां पतिरक्षय ऐलप्रदाय व्युतः ये तीर्थानि प्रचरन्ति सर्गावन्तो निषङ्गिणः य एतावन्तश्च भूयागं सत्यदिशो रुद्रावितस्थिरे तेषागं सहस्रयोजने वदन्वानि जन्मते नमो रुद्रेभ्यो ये पृथिव्यां ये एन्दरिक्षे ये दिवि येषामन्नं वादो वर्षमिषवत् तेभ्यो दश प्राचेर्दश दक्षिणा दश प्रतीचेर्दशोदीचेर्दशोर्ध्वा तेभ्यो नमस्तेनो मृडयन्तु ते यं धिष्णो यश्च नोद्वेष्टितम्भो जम्बे ददामि त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्योर्मुक्षीयमामृतात् यो रुद्रो अग्नो यो अप्सु य ओषधेषु यो रुद्रो विश्वा भुवना विवेश तस्मै रुद्राय नमो अस्तु तमुष्टियस्सुषुत्सन्वायो विश्वस्य क्षयति वेषजस्य यक्ष्वा महेशो मनसाय रुद्रन्नमो धर्देवमसुरन्दुवस्य अयं मे हस्तो भगवान् अयं मे भगवत्तरः अयं मे विश्ववेषयोऽयं शिवाभिमर्शनः ये ते सहस्रमयुधं वाचा मृत्यो मृत्याय हन्दवे तान् यज्ञस्य मायया सर्वान् वयजामहे मृत्यवे स्वाहा मृत्यवे स्वाहा ॐ नमो भगवते रुद्राय विष्णवे मृत्युर्मे पाहि प्राणानां घृन्दिरतिरुद्रो मामिशान्तकः
तेनान्येन आप्यायस्व नमो रुद्राय विष्णवे मृत्युर्मे पाहि ॐ शान्ति शान्ति शान्तिः सदाशिवोऽम् सजोषसे मा वर्धन्तु वाङ्गिरः द्युम्नेर्वाचेऽभिरागतं वाचश्च मे प्रसवश्च मे प्रयतिश्च मे प्रसिद्धिश्च मे धीतिश्च मे क्रतुश्च मे स्वरश्च मे श्लोकश्च मे श्रावश्च मे श्रुतिश्च मे ज्योतिश्च मे सुवश्च मे प्राणश्च मे पानश्च मे व्यानश्च मे शुच्च मे चित्तं च महातीतं च मे वाक्च मे मनश्च मे चक्षुश्च मे श्रोत्रं च मे दक्षश्च मे बलं च ओजश्च मे सहश्च आयुश्च मे जरा च आत्मा च मे तनूश्च मे शर्म च मे वर्म च मे अङ्गानि च मे तानि च मे परोगुंठि च मे शरीराणि च मे ज्येष्ठं च आधिपत्यं च मे मन्युश्च मे भामश्च मे मच्च मे भच्च मे जयमा च मे महिमा च मे वरिमा च मे प्रतिमा च मे भट्मा च मे द्राहुया च मे वृद्धं च मे वृद्धिश्च मे सत्यं च मे श्रद्धा च मे जगश्च मे धनं च मे वशश्च मे तुषिश्च मे क्रीडा च मे मोदश्च मे जातं च मे जनिष्यमाणं च मे सूक्तं च मे सुहृदं च मे वित्तं च मे वेद्यं च मे भूतं च मे भविष्यच्च मे सुखं च मे सुभदं च मरुद्धं च मरुद्धिश्च मे क्लिप्तं च मे क्लिप्तिश्च मे मतिश्च मे सुमतिश्च मे शञ्च मे मयच्च मे प्रियं च मे नुकामश्च मे कामश्च मे सौमनसश्च मे भद्रं च मे स्थेयश्च मे वस्यश्च मे यशश्च मे भगश्च मे द्रविणं च मे यन्धा च मे धर्ता च मे क्षेमश्च मे धृतिश्च मे विश्वं च मे महच्च मे संविश्य मे ज्ञात्रं च मे सोच्च मे प्रसोच्च मे क्षीरं च मे लयच्च मृतं च मे मृदं च मे यक्ष्मं च मे नामयच्च मे जैवादुच्च मे दीर्घायुक्तं च मे अनमित्रं च मे भयं च मे सुखं च मे शयनं च मे शोषा च मे सुदिनं च मे ऊर्च मे सुनृदा च मे पयच्च मे रसच्च मे घृतं च मे मधु च मे सग्धिश्च मे सपीदिश्च मे कृषिश्च मे विट्टिश्च मे जैत्रं च म उद्भिद्यं च मे रयिच्च मे रायच्च मे पुट्टं च मे पुट्टिश्च मे विभुज मे प्रभुज मे बहुज मे भूयश्च मे पूर्णं च मे पूर्णतरं च मे क्षितिश्च मे पूयवाच मे नं च मे क्षुच्च मे बृहयश्च मे यवा आच मे माषा आच मे तिला आच मे मुद्घा च मे खल्वा आच मे गोधूमा आच मे मसुरा आच मे प्रियंगवच्च मे अणवच्च मे श्यामागा आच मे नीवारा आच मे अश्मा च मे मृत्तिका च मे गिरयच्च मे पर्वताच्च मे सिकताच्च मे वनस्पतयश्च मे हिरण्यं च मे यच्च मे सीसं च मे त्रभुच्च मे श्यामं च मे लोहं च मे घ्निच्च महापच्च मे विरुदच्च म ओषधयच्च मे कृष्टपच्यं च मे कृष्टपच्यं च मे ग्राम्या च मे पचवारण्या च यज्ञेन कल्पन्ताम् वित्तं च मे वित्तिश्च मे भूतं च मे भूतिश्च मे वसु च मे वसतिश्च मे कर्म च मे शक्तिश्च मे अर्कच्च म येमच्च म इदिश्च मे गतिश्च मे अग्निश्च म इन्द्रश्च मे सोमश्च म इन्द्रश्च मे सपिता च म इन्द्रश्च मे सरस्वती च म इन्द्रश्च मे पूषा च म इन्द्रश्च मे बृहस्पतिश्च म इन्द्रश्च मे मित्रश्च म इन्द्रश्च मे वरुणश्च म इन्द्रश्च मे त्वष्टा च म इन्द्रश्च मे धाता च म इन्द्रश्च मे विष्णुश्च म इन्द्रश्च मे शिनौ च म इन्द्रश्च मे मरुदश्च म इन्द्रश्च मे विश्वे च मे देवा इन्द्रश्च मे पृथिवी च म इन्द्रश्च मे अन्तरिक्षं च म इन्द्रश्च मे द्यौश्च म इन्द्रश्च मे दिशश्च म इन्द्रश्च मे मूर्धा च म इन्द्रश्च मे प्रजापतिश्च म इन्द्रश्च मे अगंशुश्च मे रश्मिश्च मेधा आभ्यश्च मे दिपतिश्च मुभागंशुश्च मे दर्यामच्च म इन्द्रवायवच्च मे मैत्रा वरुणश्च माश्विनश्च मे प्रतिप्रस्थानश्च मे शुक्रश्च मे मन्थी च माग्रहणश्च मे वैश्वदेवश्च मे ध्रुवश्च मे वैश्वानरश्च मदुग्रहा च मे दिग्गया आच मेन्द्राग्निश्च मे वैश्वदेवश्च मे मरुत्वतीया आच मे माहेन्द्रश्च मादित्यश्च मे सावित्रश्च मे सारस्वतश्च मे पौष्णश्च मे पात्नीवतश्च मे हारियोजनश्च मे यद्मच्च मे बर्हिश्च मे वेदिश्च मे दिष्णयाश्च मे
सुजच्च मे चमसाच्च मे ग्रावाणच्च मे स्वरवच्च मुपरवाच्च मे दिशपणे च मे द्रोणकलशच्च मे वायव्यानि च मे भूतभृच्च माधमनीयच्च माग्नेन्द्रञ्च मे अविर्धानं च मे गृहाच्च मे सदच्च मे प्रोडाशाच्च मे पचताच्च मे अवभृतच्च मे सुखाकारच्च मे अग्निच्च मे कर्मच्च मे अर्कच्च मे सूर्यच्च मे प्राणच्च मे श्वमेतच्च मे पृथिवी च मे दिदिच्च मे दिदिच्च मे द्यौश्च मे शक्वरीरङ्गलज्योतिषच्च मे यज्ञेन कल्पन्तामृच्च मे सामच मे स्तोमच्च मे यजुच्च मे दीक्षा च मे तपश्च मरुतुश्च मे व्रतं च मे होरात्रयो वृत्या बृहद्रतन्तरे च मे यज्ञेन कल्पेताम् गर्भाच्च मे वस्साच्च मे त्रविश्च मे त्रवी च मे दित्यवाच्च मे दित्यौही च मे पञ्जाविश्च मे पञ्जावी च मे त्रिवत्सच्च मे त्रिवत्सा च मे तुर्यवाच्च मे तुर्योही च मे पट्टवाच्च मे पट्टौही च मे उक्षा च मे वशा च वृषभश्च मे मेघच्च मे नड्वाञ्च मे धेनुश्च मायुर्यज्ञेन कल्पताम् प्राणो यज्ञेन कल्पतामपानो यज्ञेन कल्पताम् व्यानो यज्ञेन कल्पताम् चक्षुर्यज्ञेन कल्पताम् श्रोत्रं यज्ञेन कल्पताम् मनो यज्ञेन कल्पताम् वाक् यज्ञेन कल्पताम् आत्मा यज्ञेन कल्पताम् यज्ञो यज्ञेन कल्पताम् एका च मे दिश्च च मे पञ्च च मे सप्त च मे नव च मे एकादश च मे त्रयोदश च मे पञ्चदश च मे सप्तदश च मे नवदश च मे एकविंशतिश्च मे त्रयोविंशतिश्च मे पञ्चविंशतिश्च मे सप्तविंशतिश्च मे नवविंशतिश्च मे एकत्रिंशच्च मे त्रयत्रिंशच्च मे चतुस्रश्च मे अष्टौ च मे द्वादश च मे षोडश च मे विंशतिश्च मे चतुर्विंशतिश्च मे अष्टाविंशतिश्च मे द्वात्रिंशच्च मे षट्त्रिंशच्च मे चत्वारिंशच्च मे चतुश्चत्वारिंशच्च मे अष्टाचत्वारिंशच्च मे वाचच्च प्रसवच्च अभिजच्च क्रतुश्च शुभश्च मूर्धा च व्यस्न्यच्च ध्यायनच्च अन्ध्यश्च भुवनश्च भुवनश्चाधिपतिश्च इडा देवहोर्मनुर्यज्ञने बृहस्पतिरुक्ता मदानि सकंसिदद्विश्वे देवासोक्तवाच पृथिवीमा धर्मामायिकं ते मधुमनिष्ये मधुजनिष्ये मधुवक्ष्यामि मधुवदिष्यामि मधुमतीं देवेभ्यो वाचमुध्यासकं शुश्रूषेण्यां मनुष्येभ्यस्तं मा देवा अवन्तु शोभायै पितरोऽनुमदन्तु ॐ शान्ति शान्ति शान्तिः